आचार्य द्वितीय खंड है साहित्य विभाग है तृतीय प्रश्न पत्र नेषद महाकाव्य से विवेचना। डॉक्टर सीताराम शर्मा हम प्रोफेसर प्राचार्य विभागाध्यक्ष से राजकीय धुलेश्वर आचार्य संस्कृत महाविद्यालय मनोहरपुर जयपुर। नेषदस्य महाकाव्यत्वम् इति विषये विवेचनं कुर्मः। बृहत्त्रयी ग्रंथेषु किरातार्जुनीयं भारवे माघस्य शिशुपालवधं श्रीहर्षस्य नैषधीयचरितम् इति गणना विधीयते। चर्चां कुर्मः वयं नेषदस्य महाकाव्यत्वस्य। महाकवि श्रीहर्ष प्रणीत ग्रंथ है नेषद महाकाव्य। अत्र महाकाव्यस्य समस्त गुणानाम् उपस्थिति वर्तते। अस्य महाकाव्यस्य इतिवृत्तः कथानकः महाभारतस्य वनपर्वात् उद्धृतः। 22 सर्गेषु उपनिबन्धनम्। अस्य नायकः महाराज नलः धीरोदात्त प्रकृत्या नायकः। विशिष्ट गुणगणः विभूषित क्षत्रिय वंशजः नायकः। अत्र श्रृंगार अंगिरसः वर्तते। वीरकरुण हास्यादि रसानाम् अंगरूपेण वर्णनं प्रस्तुतम्। मुखादि संधिनां सम्यक् निर्वाहे तथा वस्तु अपि ऐतिहासिकः। यत् महाराज नलः निषद देशस्य नृपः दमयन्ती प्राप्ति एव तस्य फलम्। महाकाव्यस्य प्रारंभः वस्तु निर्देशात्मकः मंगलाचरणः अनेनैव प्रारंभः। सर्गे नाति दीर्घः नाति स्वल्पः। सर्गस्य प्रत्येकस्य एकैव छन्दस्य प्रयोगं विहितम्। सर्गान्ते छंद परिवर्तनं प्राप्यते। 12 सर्गे यद्यपि विभिन्न छन्दानां प्रयोगं कृतं कविना वंशस्थस्य बाहुल्यं प्राप्यते। महाकाव्ये प्रातःकालस्य सायंकालस्य रात्रि चंद्रमा वियोग संयोग विवाह समुद्रादीनां यथास्थानं वर्णनं प्राप्यते। चरित्र नायकस्य नामाधारितम् अस्य महाकाव्यस्य नाम नेषद महाकाव्यं वा नैषधीयचरितम् इति वर्णितम्। अनेनैव एतेषां तथ्यानाम् अनुशीलनेन निष्कर्षरूपेण कथितुं शक्नुमः यत् नेषद महाकाव्यं समस्त महाकाव्योचित विषयाणां सन्निवेशः। अतः श्रीहर्षेण सर्वांग संपूर्ण रूपेण उत्कृष्ट कोटि महाकाव्यस्य निर्माणं कृतम्। महाकाव्य लक्षणस्य निकषा घर्षितः आदर्श महाकाव्यम् इति उच्यते। श्रीहर्ष संस्कृत साहित्ये हर्षस्य अप्रतिम स्थानं प्राप्यते। तस्य काव्यकला प्रभावेन कविता कामिनी श्रीहर्ष इति उच्यते। एतादृशी प्रसिद्धि अस्ति। नवीन काव्य शैल्या शुभारंभः महाकवि भारवे कृतः तथापि पूर्ण विकासः तस्य स्वरूपस्य शैल्या स्वरूपस्य श्रीहर्षेण नैषधीयचरिते उपस्थापितम्। कवि कुलगुरु कालिदासान्तरे काव्ये यदि कलापक्षस्य आकर्षणं प्राप्यते शब्दानां सुस्निग्ध प्रयोगं वैदुष्य काव्य रचनायाः चमत्कार प्रदर्शनम
अस्या प्रवृत्त्या शनैः शनैः कलापक्षम् अभिमण्डितं कुर्वन् भावपक्षस्य शैथिल्यं प्राप्तम्। कालिदासस्य कृतिषु भावपक्षस्य प्राधान्यं प्राप्यते। तस्य कलापक्षः भावपक्षं प्रति समर्पितम्। तथापि तस्य भावपक्षः कलापक्षः द्वौ एव कवितायाः सरसत्वेन प्रस्तुतः। कालिदासान्तरे कविजनानां प्रवृत्ति कला चमत्कार प्रदर्शने उन्मुखा अभवत्। शनैः शनैः काव्ये चमत्कारम् आधारीकृत्य तम् एव गौरवम् इति आचार्याः स्वीकुर्वन्ति। तथापि चमत्कारस्य प्राधान्यम् अलङ्कृतशैल्याः सुव्यवस्थित करणे सुव्यवस्थिते महाकवि भारवी एव तस्य स्थानं गण्यते। तेन अलङ्कृतशैल्याः सृष्टि या कृता तस्य चरमोत्कर्षः माघस्य कवि प्राप्यते। कविवर भारवी भट्टी इत्यादयः आलङ्कारिककवयः तेषां प्रभावेण माघस्य कविता वनिता कला चमत्कारिणी संविति परिपूर्णा अभवत्। अतः शिशुपालवधे अलङ्कृतकाव्यशैल्या प्रयोगं कृतं माघेन। भारवी महाकवि तत्र असमर्थः गण्यते। अनेनैव श्रीहर्षस्य महाकवे श्रीहर्षस्य रसनिस्यन्दिनी सरस्वती एकाः नवीनवर्त्मस्य निर्माण कृता। श्रीहर्षेण काव्यस्य आत्मभूततत्त्वस्य विशेषतारूपेण ज्ञानं प्राप्तम्। सूक्ष्मचिन्तन काव्य मार्गे प्रवृत्तः कवि तस्य नैसर्गिक स्वच्छ उज्ज्वल कवि हृदयस्य प्रगाढं स्वरूपं काव्ये निःसृतः। तस्य काव्यशैली पूर्ववर्ती कविषु आधारिता प्रभाविता च। अतः वैदुष्य कलायाः नैसर्गिक अन्विति अस्ति। किन्तु काव्ये वैदुष्य कला चमत्कार इति त्रयस्य स्वरूपे न कापि बाधा। निसर्गरूपेण प्राणवन्त तत्त्वं रसं लक्ष्यीकृत्य काव्यनिर्माणं कृतं तेन। वस्तुतः ब्रह्मानंद सहोदर लोकोत्तर वर्णना निपुण कवि कर्म है। अतः तस्य आस्वादने सहृदय परमानंद अनुभूति भवति। यदि आनंदानुभूति प्राप्ते वैदुष्यं चमत्कार प्रदर्शनं बाधा स्यात् बाधकः स्यात् तर्हि काव्यस्य प्राणतत्त्वमेव नष्टं भवति। अतः श्रीहर्षेण अस्य रहस्यस्य विधिवत् ज्ञानं प्राप्त्वा अनुभवं कृत्वा गतिविधि कला चमत्कारम् अक्षुण्ण निर्माय स्वकाव्ये अलौकिक रसस्य धारा प्रवाहिता। इत्थमेव कारणं यत् संस्कृते गंभीर अदितिषु महाकवि कालिदासः भारवी दण्डी माघस्य प्रशंसां कुर्वन् श्रीहर्षं सर्वातिशायी प्रतिपादितं। कथितं च कथम् उपमा
कालिदासस्य भारवेरर्थ गौरवम दंडिनः पदलालित्यम माघे सन्ति त्रयोगुणा माघे सन्ति त्रयोगुणा किन्तु तदनन्तरं तावद्वा भारवे भाति यावन् माघस्य नोदयः भारवे भाति तावद्भा कदा यदा माघस्य उदयः न आसीत् यदा माघस्य उदयः आसीत् तदा उदिते च पुनर्माघे भारवे भारवेरिव अनेनैव श्रीहर्षस्य नेषधीयचरितस्य प्रभावेण संस्कृतसाहित्यमर्मज्ञाः कथयन्ति द्वितीयश्लोकम् अनेनैव कथं तावद्वा भारवे भाति यावन् माघस्य नोदयः उदिते नैषधे काव्ये क्व माघ क्वच भारवी अर्थात नैषध काव्यस्य उदिते न भारवे स्थानं न माघस्य स्थानं। महाकवि श्रीहर्षस्य जीवनपरिचयः अस्मिन् विषये चर्चां कुर्मः। संस्कृतकाव्यमनीषिणां वर्णने प्रायः अस्मिन् विषये न किमपि लब्धम्। तत्र तु स्वनामावलेषु नामावली नाम संकीर्तनमपि न प्राप्तं नाममपि न प्राप्तं। सौभाग्यवशात् श्रीहर्षेण स्वनेषधीयचरिते प्रत्येक सर्गस्य अंतिम श्लोके स्व माता पितुर्नाम संबंधे स्पष्ट संकेतः कृतः। तस्य पूज्य पितायाः नाम श्रीहीरः मातायाः नाम मातुर्नाम मामल्लदेवी पितुर्नाम श्रीहीर मातुर्नाम मामल्लदेवी। सर्गान्ते श्लोकेन ज्ञायते श्रीहर्ष कविराज राज मुकुटालंकार हीरः सुतं श्रीहीरः सुसुवे जितेन्द्रिय चयम मामल्लदेवी चयम। प्रत्येक सर्गस्य अन्ते श्लोकस्य पंक्तयः प्राप्यन्ते। अनेनैव श्रीहीर गहरवारवंशी महाराज विनय चंद्रस्य सभा प्रमुख पंडितः आसीत्। एकस्मिन् समये राजसभायां मिथिलायाः प्रख्यात नैयायिक पंडित श्री उदयनाचार्यः शास्त्रार्थे पराजितः कृतः श्रीहीरम् यथा पंक्तिषु स्पष्ट है। प्रथमं तावत् कविर्जिगीषु कथायां स्वपितृपरिभावुक मुदयनमत्यमर्षणतया कटाक्षयं तद्ग्रन्थग्रन्थी नुद्ग्रन्थयितुं खण्डनं प्रारिप्सुश्चतुर्विधपुरुषार्थैरभिमान मानवधीयमानमवधीर्य मानसमेकतानतां निनाय। राज्ञा समक्षी शास्त्रार्थे पराजितः श्रीहीरः स्वपुत्रम् उक्तवान् भो पुत्र यदि त्वं सुपुत्रं मम तर्हि मम विजेतारम् उदयनाचार्यं पराजितं कर्तुं समर्थः भवति तर्हि प्रदर्श्य इति पितुराज्ञा शिरोधार्यं कृत्वा श्रीहर्षेण व्याकरण न्याय वेदांत सांख्य योग ज्योतिष मंत्रशास्त्राणां सांगोपांगाध्ययनं कुर्वन् चिंतामणि
मंत्रस्य 1 वर्षपर्यन्तम् अनुष्ठानं कृत्वा भगवती त्रिपुरायाः दर्शनं प्राप्तम्। भगवती त्रिपुरायाः वरदानेन एतादृशी अप्रतिम विद्वत्ता प्राप्ता तेन यस्य कथने तस्य कथनं न कोऽपि विद्वान् ज्ञापितुं समर्थः। स्वस्थितिं दृष्ट्वा पुनः भगवती त्रिपुरायाः आराधना कृत्वा साक्षात्कारेण प्रार्थनाः कृताः। कविना भगवती भवत्कृपया प्राप्त ज्ञानं मम निरर्थकम्, यतो हि मम कथनस्य अवबोधनं कर्तुं कोऽपि विद्वान् समर्थः नास्ति। अतः प्रार्थना अस्ति यत् एतादृशस्य वरस्य दानं मम पक्षे करोतु, यत् मम कथनस्य अवबोधनं प्राप्तुं समर्थाः भवन्ति जनाः। अनेनैव अर्धरात्रिमध्ये आर्द्रवस्त्रं शिरोपरि निक्षिप्य दधिभक्षणं कृत्वा कफप्राबल्ये वशात् जाड्यसञ्चारात् सर्वे जनाः त्वकथनं भवतः कथनम् अवबोधितुं समर्थाः भविष्यन्ति। एतादृशं बुद्धजनाः श्रीहर्षस्य लेखनम् अवबोधितुं समर्थाः अभवन् इति श्रुति वर्तते। कवेर पिता विजेता श्री उदयनाचार्यं कटाक्षं कर्तुं श्लोकोऽयम् उच्यते। कथयति च साहित्ये सुकुमार वस्तुनि दृढ़न्यायेन ग्रन्थिले तर्के वा मयि संविधातरि समं लीलायते भारती शय्या वास्तु मृदुतरच्छदवती दर्भाङ्गुरैरास्त्रिताः भूमिर्वा हृदयङ्गमो यदि पतिस्तुल्या रतिर्योषिताम्। अस्य हिन्द्यार्थं सुकुमार वस्तु संपन्न चाहे साहित्य हो अथवा दृढ़ न्याय की ग्रंथियों से युक्त तर्क शास्त्र की रचना हो, मेरे रचयिता होने पर सरस्वती समान रूप से क्रीड़ा करती है। यदि पति मन को अच्छा लगने वाला है तो चाहे कोमल शैया हो अथवा दर्भ के अंकुर से आवृत भूमि, रमणियों के लिए रति भूमि समान रूप से सुखदायिनी होती है। इस श्लोक को सुनकर उदयनाचार्य ने इनको संबोधित करते हुए लिखा कि संप्रति आपके समान अन्य कोई विद्वान नहीं है। उदयनाचार्य ने लिखा, हिंस्रा संति सहस्रशोऽपि विपिने सौंदर्य विरोधता तस्यैकस्य पुनः स्तुविमहि महसिंहस्य विश्वोत्तरम् केली कौलकुलैर्मदौ मदकलै कोलाहलं नाहलै संहर्षो महिषैश्च यस्य मुमुचे साहंकृते हुंकृते। अस्य अभिप्रायं यत् वने स्वाभिमानी सहस्र जीवजन्तवः निवसन्ति, किन्तु केवलं सिंहस्य लोकोत्कृष्ट तेजस्य प्रशंसा क्रियते, यस्य मदपूर्ण हुंकारेण शूकराणां यूथः क्रीडां त्यजति इत्यर्थः।
मदोन्मत्त जीवः मदम त्यजति। बाघ गर्जना, बाघ है, गर्जनम महिष है, अत्यधिक हर्षम त्यजन्ति। उदयनाचार्यस्य कथनम इदम श्रुत्वा श्रीहर्षस्य क्रोधः शान्तः अभवत्। महाराज जयंत चंद्र द्वौ विद्वांसौ स्वसभायाम् आहूय स्वागत सत्कारं कृतं। लक्ष्य में एक स्वर्ण मुद्रा अर्पितवन्तः। अनेक ग्रंथानां रचना कृता तेन। नृपस्य गुणग्राहिता प्रभावेण तस्य प्रशंसायाम् एकस्य श्लोकस्य रचना कृता। गोविन्दनन्दनतया च वपुश्रिया च मास्मिन् नृपे कुरुतः कामधियं तरुण्यः अस्त्रीकरोति जगतां विषये स्मरः स्त्री रश्रीजनः पुनरनेन विधीयते श्री। पश्चाभिप्रायं हिंद्याम् अत्र उक्तं मया। हे तरुणियों, गोविंद नंदन होने और अप्रतिम शारीरिक सौंदर्य के कारण ही तुम लोग इस राजा को कामदेव न समझो, क्योंकि कामदेव तो विश्व विजय की इच्छा से स्त्रियों को अपना अस्त्र बनाता है, किंतु यह राजा युद्ध में पुरुषों को भी स्त्री बना देता है, स्त्रियों के समान असहाय बना देता है। अतः साक्षात कामदेव है। अस्य श्लोकस्य सुस्पष्ट व्याख्या अपि कृता। अनेनैव नृपः अत्यधिक प्रभावितः अभवत्। कान्यकुब्जेश्वर राजा जयचंद्र से सभायां सदस्यता अपि प्राप्ता तेन। कान्यकुब्जेश्वर महाराज जयचंद्र से प्रेमणा नेषदीय चरित्र महाकाव्यस्य रचना कृता श्रीहर्षेण। नेषदीय चरित्रं दृष्ट्वा महाराज जयचंद्र अत्यधिक प्रसन्न अभूत्। श्रीहर्षस्य अभिनंदनं कृत्वा कथितं च सम्प्रति भवान् कश्मीरं प्रस्थानं करोतु। तत्र शारदा पीठे देवी सरस्वती निवसति। तत्र नेषदीय चरित्र महाकाव्यं सरस्वतीम् अर्पितम् इति मम इच्छा। निर्दोष ग्रंथस्य शिरः कंपन पूर्वकम् अभिनंदनं करोति सरस्वती, परंतु यदि ग्रंथः सदोषः है तर्हि तस्य तिरस्कारं कृत्वा क्षिपति इति उक्त्वा विपुलधनराशिं प्रदत्त्वा श्रीहर्षं नेषदीयचरितस्य प्रामाणिकता अर्थं प्रामाणिकताया वशात् कश्मीरं प्रेषितवान्। कश्मीर प्रदेशे गत्वा महाकाव्यं शारदापीठे स्थित भगवती सरस्वत्याः करकुशाशयोः शय्यसु समर्पितवान् कवि। महाकाव्यं सरस्वत्याः क्षिप्तं तिरस्कारेण भगवत्याः निवेदनं तेन कृतं यत् मम महाकाव्यम् अनादरं कृत्वा कथं क्षिप्तवती, कै दोषः अत्र, अवबोधयतु माम् इति कथनेन सरस्वती उक्तवती
यत् एकादश सर्गे चतुष्षष्टि श्लोके माम भगवत विष्णुपत्या प्रतिपादिकत्वेन मम कौमार्यं लुप्तं कृतं तेन, अतएव तव कृति तिरस्कृता मया क्षिप्ता इति वाक्यं श्रुत्वा पुराणपाठ दृष्ट्वा श्रीहर्षेणोक्तं किम एकस्मिन् अवतारे विष्णु स्वरूपं पतिरूपेण न स्वीकृतं, किम लोकेऽपि भवती विष्णुपत्नी नैव कथ्यते, व्यर्थैव मम सत्यकथने क्रुद्धा, मम कृत्याः अनादरं करोति इति श्रुत्वा सरस्वती नैषधीयचरितं स्वकरे उत्थाप्य विद्वद्भिः समक्षे अभिनन्दनं कृतम् इति तत्र लिखितम्। देवी पवित्रित चतुर्भुजवाम भागा वागालपतत् पुनरिमां गरिमाभिरामाम् एतस्य निष्कृप कृपाण सनाथ पाणे पाणिगृहादनुगृहाण गणं गुणानाम्। तदनन्तरं श्रीहर्षेण विद्वेद्भिः निवेद्यते यत् भवन्तः सदृशानां गुणिजनानां समक्षे भगवत्याः मम कृते अभिनन्दिताः, अतः माधवदेवेन कृति शुद्धता या प्रमाणं प्रदातुं शक्यते। तदनन्तरं महाराजं जयचन्दनं दर्शयितुं समर्थोऽस्मि। अनेनैव ईर्ष्यालुपण्डितानां तस्य कृति नैषधीयचरितं नृपं प्रति दर्शयितुं प्रमाणपत्रं न प्रदत्तम्। येन कारणेन तत्र नैकमासपर्यन्तं श्रीहर्षः तत्र स्थितः अभवत्, निवसितः। अत्यधिक समयावसात् कवि दरिद्रतां प्राप्त, तस्य वस्तु किंचित आवश्यक सामग्री अपि तत्र विक्रीता। तेन एकस्मिन् दिने नद्यातटे रुद्रमन्त्रस्य जापं कृतवान् से। तदनन्तरं जलाहरणाय स्त्रीद्वयं तत्र समायातः, तेषु परस्परं कलह जाता है। कलहेन राजदरबारे गतवती, राजा समक्षे तत्र कोऽपि ब्राह्मणः अपि तत्र आसीत्। साक्षिरूपेण महाकविम् आहूतवान् नृपः। तत्र कलह विषये पृष्टवान्। तर्हि हर्षेणोक्तम् अहं परदेशीयोऽस्मि, एतेषां स्त्रीणां भाषावबोधने असमर्थोऽस्मि, तथापि तेषां कलहस्य वार्ताः यथा तथा वर्णितुं शक्नोमि। तर्हि राज्ञे श्रीहर्षस्य कलहवार्तां श्रुत्वा असाधारण स्मरणशक्त्याः अत्यधिक आश्चर्यवान् अभवत्। तदनन्तरं हर्षस्य सत्कारं कृत्वा परिचयः पृष्टवान्। श्रीहर्षेण अथ तः इति पर्यन्त स्वयात्रायाः वृत्तान्तः वर्णितः।
नृपसमक्षे श्रीहर्षस्य वृत्तान्तं श्रुत्वा नृपः तं राजपण्डितानां धिक्कं कृत्वा कथम इत्थं कथनम् उक्तं च वरं प्रज्वलिते वन्ना वन्वायेनेहि तं वपु न पुनर्गुणसम्पन्ने कृतः स्वल्पोऽपि मत्सरः। अस्याभिप्रायं हिंद्यां दहकती हुई अग्नि में शरीर को शीघ्र ही जला डालना अच्छा है, परंतु गुणी पुरुष के साथ थोड़ी भी ईर्ष्या करना उचित नहीं है। वह गुणविहीन अवस्था श्रेष्ठ है जिसमें कोई ईर्ष्या नहीं रखता, क्योंकि गुणियों के प्रति वैमुख्य बड़े बड़े विद्वानों में भी देखा गया है। इसलिए तुम अपने घर में ले जाकर इनका समुचित स्वागत सत्कार करो। राजा का कथन सुनकर के नेषद महाकाव्य की प्रशस्ति में श्रीहर्ष ने ये श्लोक सुनाया। यथा यूनस तद्वत् परम रमणीयापि रमणी कुमाराणामन्तः कर्णहरणं नैव कुरुते मदुक्ति चेन्मदयति सुधी भूयः सुधियः किमस्यानां स्यादरसत् पुरुषाराधान रसई। अर्थात परम रमणीय रमणी जिस प्रकार युवकों के चित्त को अपनी ओर आकर्षित कर लेती है, क्या वह उसी प्रकार बालकों के चित्त को भी चुरा सकती है। मेरी उक्ति काव्य यदि सुधारस बनकर सुधियों के चित्त को आप्यायित करती है तो इसे रसहीन पुरुषों की आराधना करने की क्या आवश्यकता है। इस कथन को सुनकर राजपंडित सर्वे लज्जिताः अनुभवन्ति स्म। श्रीहर्षस्य समुचित स्वागत सत्कारेण महाकाव्ये नेषदस्य शुद्धतां राजमुद्रांकित प्रमाणपत्रं सादरं प्रदत्तवन्तः सर्वे। अनेनैव राजमुद्रांकित प्रमाणपत्रं ग्राह्य पुनः महाराज जयचंद्रस्य समीपं गत्वा कश्मीरस्य वृत्तान्तं सम्पूर्णं वर्णितवान् श्रीहर्षः। अनेन प्रकारेण हर्षस्य परिचयः अत्र प्रस्तुतः इति अलम्।